ॐ ग्लौं गं गणपते नमः श्रीगुरुभ्यो नमः श्रीगणपतिस्तवः ब्रह्मविष्णुमहेशा ऊचुः अजं निर्विकल्पं निराकारमेकं निरानन्दमुद्वैतमानन्दपूर्णं परं निर्गुणं निर्विशेषं निरीहं परब्रह्मरूपं गणेशं भजेम गुणातीतमान्द्यं चिदानन्दरूपम् चिदाभासकं सर्वगं ज्ञानगम्यं मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेम जगत्कारणं कारणज्ञानरूपं सुरादिं सुखादिं युगादिं गणेशं जगद्व्यापिनं विश्ववन्द्यं सुरेशं परब्रह्मरूपं गणेशं भजे रजो योगतो ब्रह्मरूपं श्रुतिघ्नं सदा कार्यसक्तं हृदाचिन्त्यरूपं जगत्कारकं सर्वविद्यानिधानं परब्रह्मरूपं गणेशं नताः स्मः सदा सत्त्वयोगं मुदा क्रीडमानं सुरारीन्हरन्तं जगत्पालयन्तम् अनेकावतारं निजज्ञानहारम् सदा विष्णुरूपं गणेशं नमामः तमो योगिनं रुद्ररूपं त्रिनेत्रं जगद्धारकं तारकं दानहेतुम् अनेकागमैस्वं जनं बोधयन्तं सदा सर्वरूपं गणेशं नमामः तमस्तोमहारं जनाज्ञानहारं त्रयीवेदसारं परब्रह्मपारम् मुनिज्ञानकारं विदूरे विकारं सदा ब्रह्मरूपं गणेशं नमामः निजैरोषधीस्तर्पयन्तं करोत्यै सरौघान् कलाभिः सुधास्राविणीभिः दिनेषां तु सन्तापहारं द्विजेशं शशाङ्कस्वरूपं गणेशं नमामः प्रकाशस्वरूपं नभोवायुरूपं विकारादिहेतं कलाकालभूतम् अनेकक्रियानेकशक्तिस्वरूपं सदाशक्तिरूपं गणेशं नमामः प्रधानस्वरूपं महत्तत्त्वरूपं धरावारिरूपं दिगीशादिरूपम् असत्सत्त्वरूपं जगद्धेतुभूतं सदा विश्वरूपं गणेशं नता त्वदीये मनस्थापयेध्रियुग्मे जनो विघ्नसङ्घान्नपीडां लभेत लिम्बे विशाले स्थितोऽयं जनोध्वान्तपीडां कथं वा लभेत वयं भ्रामिता सर्वथा ज्ञानयोगादलब्धा तवाङ्घ्रिं बहून् वर्ष इदानीमवाप्तास्तवैव प्रसादात् प्रपन्नान् सदा पाहि गणेश उवाच इदं यः पठेत् प्रातरुद्धाय धीमान् त्रिसन्ध्यं सदा भक्तियुक्तो विशुद्धः सपुत्रान् श्रियं सर्वकामान् लभेत परब्रह्मरूपो भवेदं इति गणेशपुराणे उपासनाखण्डे త్రయోదశోధ్యాయ శ్రీ గణపతి ఇప్పటి వరకు ఈ వీడియో విన్నందుకు ధన్యవాదాలు ఇలాంటి వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి బెల్ బటన్ని యాక్టివేట్ చేసుకోండి